ॐ नमो नारायणाय। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं। यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्तुवन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः। ध्यानावस्थितः तद्गतेन मनसा पश्यन्ति यं योगिनो यस्यन्तं न विदुःसुरासुरगणा देवाय तस्मै नमः। अथ श्रीमद्भगवद्गीता माहात्म्यम्। ॐ श्री परमात्मने नमः। गीताशास्त्रमिदं पुण्यं यः पठेत् प्रयतः प्रमान् विष्णुपदम् अवाप्नोति भयशोकादिवर्जितः। गीताध्ययनशीलस्य प्राणायामपरस्य च नैव सन्ति हि पापानि पूर्वजन्मकृतानि च। मलनिर्मार्जनं पुंसां जलस्नानं दिने दिने सकृद्गीताभ्यसिस्नानं संसारमलनाशनं। गीतासु गीता कर्तव्या किमन्यैस्तविस्तरैः या स्वयं पद्मनाभस्य मुखपद्माद् विनिसृता। भारतमृतसर्वस्वं विष्णुर्भक्ताद् विनिसृतं। गीता गङ्गदकं पीत्वा पुनर्जन्म न विद्यते। सर्वोपनिषदो गावो दुग्धा गोपालनन्दनः पार्थो वत्सा सुधीर्भोक्त्या दुग्धं गीतामृतं महत्। एकं शास्त्रं देवकीपुत्रगीतम् एको देवो देवकीपुत्र एव एकमन्तस्तस्य नामानि यानि कर्माप्यकं तस्य देवस्य सेवा। अथ श्रीमद्भगवद्गीता अर्जुनविषादयोगो नामक प्रथमोऽध्याय आरभ्यते। धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुजुत्सवः मामकाः पाण्डवाश्चैव किमकुर्वत सञ्जय। सञ्जय उवाच दृष्ट्वा तु पाण्डवानीकं दूढं दुर्योधनस्त्वदा आचार्यमुपसंगम्य राजा वचनमब्रवीत्। पश्यतां पाण्डुपुत्राणाम् आचार्य महतीं च मुं बूढं द्रुपदपुत्रेण तव शिष्येण धीमता। अत्र शूरा महेश्वासा भीमार्जुनसमायुधि युधाना विराटश्च द्रुपदश्च महारथः धृष्टुकेतुश्चेकितानः काशीराजश्च वीर्यवान् पुरजित्कुन्तिभोजश्च शैवश्च नरपुङ्गवः युधामन्युश्च विक्रान्ता उत्तमौजाश्च वीर्यवान् सुभद्रा द्रौपदेयश्च सर्व एव महारथः। अस्माकं तु विशिष्टाये तान्निबोधद्विजोत्तम नायका मम सैन्यस्य संगर्थान्तान् ब्रवीमि ते। भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सोमदत्तिस्तथैव च अन्ये च बहवो शूरा मदर्थे त्यक्तजीविताः नानाशस्त्रपहरणाः सर्वे युद्धविशारदाः। अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितम् पर्याप्तं तिदमेतेषां बलं भीमाभिरक्षितम्। अयनेषु च सर्वेषु यतभागम् अवस्थिताः
भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि तस्य सञ्जनयन् हर्षं कुरु विद्धः पितामहः सिंहनादं विनद्यश्वैः शङ्खं दद्मौ प्रतापवान् ततः सङ्ख्याश्च भैर्यश्च पनवानकगोमुखाः सहसैव अवहन्यन्त्य सशब्दस्तु मूलोऽभवत् ततो सेतैर्युक्ते महती सन्ध्यनस्थितौ माधवा पाण्डवाश्चैव दिव्यौ शङ्खौ प्रदद्मतुः पाञ्चजन्यं ऋषिकेश देवदत्तं धनञ्जयः पौण्ड्रं दद्मौ महासङ्ख्यं भीमकर्मा वृकोदरः अनन्तविजयं राजा कुन्तीपुत्र युधिष्ठिरः नकुलः सहदेवश्च सुघसौमणिपुष्पकौ काश्यश्च परमेश्वासः शिखण्डी च महारथाः धृष्टद्युम्नो विराटश्च सात्यकीश्च पराजितः द्रुपदो द्रौपदेयश्च सर्वसा पृथिवीपते सौभद्रश्च महाबाहुः शङ्खं दद्मो पृथक् पृथक् सघौषधार्तराष्ट्राणां हृदयानि व्यदारयत् नभश्चापृथिवीं चैव तमुलो व्यनुनादयन् अथ व्यवस्थितं दृष्ट्वा धार्तराष्ट्रं कपिध्वजः प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डवः ऋषिकेशं तदा वाक्यम् इदमाह महीपते अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापयाम्यच्युत यावदेतन्निरीक्ष्वेऽहं युद्धकामान् अवस्थितान् कौर्माया सह योद्धव्यम् अस्मिन् रणसमुद्यमे युत्समानान् अवेक्ष्वेऽहं या एतत्र समागताः धार्तराष्ट्रस्य दुर्बुद्धे युद्धे प्रियचिकीर्षवः सञ्जय उवाच एवमुक्त्वा ऋषिकेशः गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम् भीष्मद्रोणाप्रमुखतः सर्वेषां च महीक्षितम् उवाच पार्थ पश्वैतान् समवेतान् कुरूनिति तत्र पश्वस्थितान् पार्थः पितॄनथो पितामहान् आचार्यान् मातुलान् भर्तॄन् पुत्रान् पौत्रान् सखींस्तथा स्वसुरान् सुहृदश्चैव सेनयोरुभयोरपि तान् समीक्ष्वा सकन्त्वेयः सर्वान् बन्धून् अवस्थितान् कृपया परयाविष्ट वृषिदन् इदमब्रवीत् अर्जुन उवाच दृष्टेमं सजनं कृष्ण युयुत्सं समुपस्थितं सीदन्ति मम गात्राणि मुखं च परिशुष्वति वेपुथश्च शरीरे मे रोमहर्षश्च जायते गाण्डीवं संसते हस्तात् तच्चैव परिदह्यते न च शक्नोमि अवस्थातुं भ्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयानुपश्यामि हत्वा सजनमाहवे न कंसे विजयं कृष्ण न च रायं सुखानि च किं न राज्येन गोविन्द किं भोगैर्जीवितेन वा ये समर्थे काङ्क्षितं नो राज्यं भोगसुखानि च तैमेव स्थिता युद्धे पानं त्यक्त्वा धनानि च आचार्या पितरः पुत्रा तथैव च पितामहाः मातुलः श्वशुरः पौत्राः शालासम्बन्धिनस्तथा
एतन्नाहन्तुमिच्छामि घ्नतोऽपि मधुसूदन अपि त्रैलोक्यराज्यस्व हेतः किं नु महि कृते निहत्तो धर्तराष्ट्रान् का प्रीतिः सज्जनार्दन पापमेव अस्यैदस्मान् हत्वा तान् अततायिनः तस्मान् अर्हा वयं हन्तुं धर्तराष्ट्रान् सबान्धवान् सजनं हि कथं हत्वा सुखिनः स्वं माधव यद्यप्येते न पश्यन्ति लोभोऽपुहत चेतसः कुलक्षयकृतं दोषं मित्रद्रोहे च पातकं कथं न ज्ञेयमस्माभिः पापतस्मात् निवर्तितुम् कुलक्षयकृतं दोषं प्रपश्यद्भिः जनार्दन कुलक्षये प्रणश्यन्ति कुलधर्मा सनातनाः धर्मे नष्टे कुलं कृत्स्नम् अधर्माभिर्भवत्युत अधर्माभिर्भवत्कृष्ण प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वर्ष्णेय जायते वर्णशङ्करः शङ्करा नरकायैव कुलघ्नानां कुलस्य च पतन्ति पितरो ह्येषं लुप्तो पिण्डोदकक्रियाः दोषैरेतैः कुलघ्नानां वर्णसंकारकारकैः उत्साद्यन्ते याति धर्माः कुलधर्माश्च शास्यताः उत्सन्यो कुलधर्माणां मनुष्याणां जनार्दन नरके नियतं वास भवतीत्यनुशुश्रुमा अहोवत् महत्पापं कर्तुं व्यवसिता वयं यद्राज्यसुखलोभेन हन्तुं सजनमुद्यताः यदि माम प्रतीकारम् अशस्त्रं शस्त्रप्राणयाः धार्तराष्ट्रारणे हन्युं तन्मे क्षेमतरं भवेत् संजय उवाच एवमुक्तार्जुनः स्वङ्खे रथोपस्थौ उपाविशत् विसृज्य सशरं चापं शोकसंविघ्नमानसः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम प्रथमोऽध्यायः। श्रीकृष्णार्पणमस्तु। ॐ तत्सत्।